नारायण स्तुति। भूर्भुवस्वः गणपति पुरसर गौर्ज्यादि अष्टादश मातृगण सह चन्द्रमल्य पुष्पाञ्जलि सहस्रधारं देवस्त्वा। भूर्भुवस्वः वसुधरा देवता आवाहयामि। यत्रागच्छ इहागच्छ इह तिष्ठ अत्र अधिष्ठानं कुरु मम पूजा गृहाण। सर्वोपचारार्थे वसुधरा देवता गन्धं नमः, पुष्पं वौषट्, धूपदीपमाल्याच्छदनार्थे पुष्पाणि वौषट्। ततो प्रार्थना। ॐ दिव्यवस्त्र दिव्यदेहा नानालङ्कारभूषिता वसुधरा महाभागा वरदा सन्तु सर्वदा। शुद्धस्फटिकसङ्काशा दिव्यशस्त्रीकरैर्वृता एकभोगा साख्यसूत्रा वसुधारा नता वयम्। ॐ नन्दकृष्ण वसिष्ठश्च वसुदेव स्वप्नस्त्रियभुजदयं सुरापानभुताद्भुतं गुरुतापकटिदयं तत्संसर्गम प्रत्यङ्गपातकम् उपपात कर्माणं रगतश्मश्रु विलोचन अङ्गुष्ठमात्र पुरुषं दुराचार दुरासदं खड्गं चर्मधरं वृद्धगमित्तक पाप विचिन्तयेत्। स्ववामे मत्स्यमुद्रायां त्रिकोण, तत बहि षट्कोण, तत बहि वृत्त, तत बहि चतुरस्रमण्डलमालिख्य मण्डल उपरि गन्धपुष्पेण पूजयते। ॐ धर्माय नमः, ॐ गङ्गायै नमः, ॐ जमुनायै नमः, ॐ गोदावर्यै नमः। ॐ सन्नो मन्त्रस्य प्रजापति ऋषि गायत्री छन्दः आपो देवता जलाभिमन्त्रणे विनियोगः। ॐ गङ्गे च जमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधि कुरु। गङ्गाद्या सरित सर्पा समुद्रं च सरांसि च आयन्तु यजमानस्य दुरितक्षयकारक। ॐ जलबिम्बाय विद्महे मीनरूपाय धीमहि तन्नो गङ्गा प्रचोदयात्। ॐ जलबिम्बाय विद्महे मीनरूपाय धीमहि तन्नो प्रचोदयात्। ॐ जलबिम्बाय विद्महे मीनरूपाय धीमहि तन्नो गङ्गा प्रचोदयात्। करोदरेण पात्र निधाय मूलमन्त्र अष्टवारं जपेत्। ॐ गङ्गा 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 ॐ ॐ ॐ ॐ ॐ ॐ। किञ्चित् अर्घ्यपात्रस्थ जल प्रोक्षणी पात्रे निधाय तत् जलेन पूजोपकरण द्रव्यं च आत्मानं प्रोक्षयते। ॐ पुष्पे पुष्पे महापुष्पे सुपुष्पे पुष्पसम्भवे पुष्पचयाभिचिन्तेन पुष्पेणां हुं फट स्वाहा। मूलमन्त्रेण देवतां स्नापयते पञ्चामृतेन। ॐ सहस्रशिरिषाः पुरुषसहस्राक्ष सहस्रपाद सेहनः उषातिरिवमातर तस्मन् अरङ्गममाभूयथयाय जन्मथ आपूजन यथा जन देव सन्तिरन्तरिक्ष सन्ति पृथिवी सन्तिराप सन्ति रोषधय सन्ति वनस्पतय सन्तिरेव शान्तिः। चक्षुदान। ॐ पुरस्तादचित्रमुत्तरतमस्येम सरदशतं दिवेम सरदशत। ॐ कृष्णेन रजसा वर्तमानि विवेकमृतमत्यं च हिरण्येन सवितार्थेन देवयाति भुवनानि तस्य नः। ॐ विघ्नेध्वन्तनिवारणे कतरणे विघ्नाटभी हव्यवाड विघ्ने व्याकुळ विमान गरुड विघ्ने भपञ्चानन विघ्ने तुङ्गगिरि प्रभेदन पवि। पुष्पं समर्पयामि। आवाहयाम्यहं जीवं जीवं सर्वगतं विभु पंचधावस्थित देहे पंचधावस्थिते सदा वरुणेन स्वभावेन वरुणेन व्यवस्थाया मंगलस्य न दृश्यस्तं प्रविशद्य नमस्तुते। ओं आं ह्रीं ह्रौं जां रां ळां वां सां सां लां ख्यां हौं सः श्री गणेश देव प्राण इह प्राण जीव इह स्थित सर्वेन्द्रियाणि इह स्थितानि वाङ् मनः श्रोत्र चक्षु जिह्वा घ्राणात्मने पंचविंशति तत्त्वानि इहागत्यं सुखं चिरतिष्ठन्तु स्वाहा। ओं जस्ति प्राणापशुषु प्रविष्टो दिवानां विष्टार्मुनय वितस्ति आत्मनवांस्वमघृतवान् हिमुताग्निगच्छ सूर्यजमानाय विन्द। ओं जनधाता बृहस्पतिरिन्द्रस्य चायुषे वपत तेन ते वपामि ब्रह्मणा जीवात विजीवनाय। ओं लंबोदराय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात्। ओं लंबोदराय विद्महे तं लम्बोदराय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात्। श्री गणेश ओम गणनन्दातिथि मंत्रस्य प्रजापति ऋषि गायत्री छन्दः श्री गणेश देवता पूजा कर्मणि विनियोगः। ओम गां अंगुष्ठाभ्यां नमः। ओम क्लीं तर्जनीभ्यां स्वाहा। ओम मध्यमाभ्यां वषट। ओम गणाङ्काभ्यां ओम ओम कनिष्ठिकाभ्यां वषट। ओम वाह करतल करपुष्टाभ्यां अस्त्राय पटध्यान। सर्वं कुलतनो गजेन्द्रमदनलम्बोदरा सुन्दरा पश्यन्दनगमदगन्धलोभधवधूप। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय स्वाहा। इदं जगन्नाथाय जगन्नाथाय चतुर्धामूर्तिभ्यः। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय स्वाहा। इदं वासुदेवाय स्वाहा वासुदेवाय। ओम उदिष्ट पुरुष किं सपेसि भयमे समुपस्थितं यदि शक्यमशक्य हों तं दुर्गे भगवती समय स्वाहा। इदं सरलादेव्यै स्वाहा सरलादेवी। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्न रुद्र प्रचोदयात् स्वाहा। इदं सांब सदाशिव स्वप्नेश्वराय महारुद्राय। ओम गणानन्तं गणपतिं हवामहे प्रियनन्तं प्रियपतिं हवामहे निधिनन्त्वां निधिपतिं हवामहे वसो मम स्वाहा। इदं गणपत्यादि घटपूजित देवताभ्य गणपत्यादि घटपूजित देवताभ्य। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय स्वाहा स्वाहा। इदं कदम्ब महापुरुषाय कदम्ब महापुरुषाय। ओम भूर्भुवस्व गणपति गौरी पद्मा सची मेधा सावित्री विजया जया देवसेना स्वाहा स्वधा मातर लोकमातर धृति पृष्टि क्षमा दृष्टि आत्मदेवता कुलदेवताभ्यो नमः स्वाहा गणपति पुरुष गौर्यादि अष्टादश मातृणे। ओम जदग्रामे जदरण्ये जश्चभाया जदेन्द्रिये जदनश्च कुर्मामयं मिदं मिहं जजामहे स्वाहा। इदं ग्रामदेवते सिद्धेश्वरी देवी स्वाहा ग्रामदेवते सिद्धेश्वरी देवी। ओम श्रीं ऐं क्रीं क्लीं त्रिपुरा देवी स्वाहा। इदं वृन्दावती देवी स्वाहा वृन्दावती देवी। ओम उग्रवीरं महाविष्णु दुरन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युर्नमाम्यहं स्वाहा। इदं लक्ष्मी नृसिंहाय स्वाहा लक्ष्मी नृसिंहाय। ओम सर्वेभ्यो देवेभ्यः स्वाहा स्वाहा सर्वेभ्यो देवेभ्यः। ओम सर्वे देवीभ्यः स्वाहा स्वाहा सर्वेभ्यो देवेभ्यः। ओम सर्वे ऋषिभ्यः। ओं मूर्धानदेवं पृथिव्यां वैश्वानरमृडं जातमग्नि कविसम्राजमतिथिं जनानां वासन्नपत्रं जनयन्त देवा अग्नये बहुषाट। না দিয়া হব। देवं पृथिव्यां वैश्वानरमृडं जातमग्नि कविसम्राजमतिथिं जनानामासन्नपात्रं जनयन्त देवा। ଟିକେ ସେଠି ମୁଣ୍ଡ ଲଗେଇ ପ୍ରଣାମ କର। ओं पूर्णादर्भी परापत सुपूर्णा पुनरापत वस्नेव विक्रीडावः ईशामूर्जं शतक्रतो स्वाहा। ओं पुनस्त्वा द्वितीया रुद्रा वसवसहमिन्धतान् पुनर्ब्रह्माणो वसुनेठजज्ञै घृतेन त्वं तन्मे वर्धय स्वाहा। सत्या सन्तो जजमानस्य कामान्। ओं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओं यज्ञपुरुषाय स्वाहा। ओं निशारूढाय स्वाहा। ओं वैश्वानराय स्वाहा। ओं प्रजापतये स्वाहा। ओं सविता प्रस्तुतं दैव्यापोन्नतुते दीर्घायत्वाय बलाय वर्चसे स्वाहा। इदं सर्वदोष संत्यर्थाय। ओं अग्नये शिष्टकृतये स्वाहा। इदं अग्नये शिष्टकृतये। होमगुन्न पूजागुन्न पूजामण्डलमागच्छ संकल्पाभीष्ट सिद्ध्यर्थ अग्निदेव नमस्तुते। आरती दिए। नमः एतद्दीपतये अग्नये नमः। एतद् सम्प्रतिग्रहीते श्री गणेशदेवाय नमो नमः। जय गणेश जय गणेश जय गणेश देवा। माता जगी पार्वती पिता महादेवा। जय गणेश जय गणेश जय गणेश देवा। माता जगी पार्वती पिता महादेवा। एकदंत महाकाय चार भुजधारी। एकदंत महाकाय चार भुजधारी। मस्तक सिंदूर सोहे मूषिके सवारी। जय गणेश जय गणेश जय गणेश देवा। माता जगी पार्वती पिता महादेवा। पान चढ़े फूल चढ़े और चढ़े मेवा। पान चढ़े फूल चढ़े और चढ़े मेवा। लड्डुअन के भोग लगे संत करे सेवा। जय गणेश जय गणेश जय गणेश देवा। माता जगे पार्वती पिता महादेवा। माता जगे पार्वती पिता महादेवा। अंधन को आँख दे तो कोढ़िन को काया। अंधन को आँख दे तो कोढ़िन को काया। बांझन को पुत्र दे तो निर्धन को दाया। जय गणेश जय गणेश जय गणेश देवा। माता जगी पार्वती पिता महादेवा। माता जगी पार्वती पिता महादेवा। सूर साम शरण आए सफल करो सेवा। सूर साम शरण आए सफल करो सेवा। भक्त जनो तोर शरण कृपा राखो देवा। भक्त जनो तोर शरण कृपा करो देवा। जय गणेश जय गणेश जय गणेश देवा। माता जगी पार्वती पिता महादेवा। जय गणेश जय गणेश जय गणेश देवा। माता जगे पार्वती पिता महादेवा। माता जगे पार्वती पिता महादेवा। आओ आओ गजानन आओ, आके भक्तों के मन की भावो। आओ आओ गजानन आओ, आके भक्तों की मन की भावो। ओम। गं गणपति नमो नमः। श्री सिद्धि विनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाबा मोरिया। ॐ गं गणपति नमो नमः। श्री सिद्धि विनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाबा मोरया। भोले शंकर की पुत्र गजानन, गौरी शंकर की पुत्र गजानन, भोले शंकर की पुत्र गजानन, गौरी माया के पुत्र गजानन, आके भक्तों की मन की भावो, आके भक्तों का संकट दुराओ। ओम गं गणपति नमो नमः। श्री सिद्धि विनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाबा मोरया। ओम गं गणपति नमो नमः। श्री सिद्धि विनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाबा मोरया। तो सिद्धि रिद्धि को संग में लाना, गौरी माया को भूल न जाना। रिद्धि सिद्धि को संग में लाना, गौरी माया को भूल न जाना। आके कीर्तन में रस बरसाओ, आके भक्तों की मन की भावो। ओम गं गणपति नमो नमः। श्री सिद्धि विनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाबा मोरया। ओम गं गणपति नमो नमः। श्री सिद्धि विनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाबा मोरया। हम सबके प्यार गजानन, सब देव से प्यारे गजानन, हम सब को प्यारे गजानन, सब देव से न्यारे गजानन, आने में देर न लगाओ, आके भक्तों की मन की भावो। आओ आओ गजानन आओ, आके भक्तों की मन की भावो। ओम गं गणपति नमो नमः। श्री सिद्धि विनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाबा मोरया। ओम गं गणपति नमो नमः। श्री सिद्धि विनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाबा मोरया। श्री गणेशाय नीराजनं समर्पयामि। ଏ ଶଳା ପାକିସ୍ତାନରେ ଦେଖିପାରିବେନି, ଏ ଭୂତ ସବୁ ଗୁଳି ମାରିଦେବେ।